गुरुरात्तविणस्तुतेस्ताः श्रीदिव्यसौरजिता मधुरार्द्रभावैः श्रीमन्महासलहरेश्वर सुप्रभातम् श्रीवैष्णवा सुचेतोद्रपुण्ड्राः भक्ताग्रजिता मधगोदया च प्राभातके स्तुतमयेत्र पठन्ति रम्यम् श्रीमन्महासलहरेश्वर सुप्रभातम् येषोच्चकस्तु सरसा कलसम्प्रोक्ष्य तीर्थम् पवित्रमभिषेचितम् भवन्तः देवादनानयद सन्वदकण्वनज्याः श्रीमन्महासलहरेश्वर सुप्रभातम् अश्वोत्थवः कुसमानदेनोः छत्रम् सजामरयुगम् मकरः पराणि एतानि वत्सरहरे प्रथमम् प्रबुद्धः श्रीमन्महासलहरेश्वर सुप्रभातम् दीक्षो प्रदत्वरदमङ्गलदोर्यघोषः त्वत्पोजनोपकरणानि च साधितानि भक्तानि माननगृहाण भवन्तदृक्षोन् श्रीमन्महासलहरेश्वर सुप्रभातम् इत्थम् महासलहरेश्वर सुप्रभातम् प्रातः पठन्तिर्जनम् एतादभक्त्या तेषाम् भवन्तु सकलान्यभिमङ्गलानि श्रीमन्नृसिंह भगवत्करुणाकटाक्षैः इत्थम् महासलहरेश्वर सुप्रभातम् प्रातः पठन्तिर्जनम् एतादभक्त्या तेषाम् भवन्तु सकलान्यभिमङ्गलानि श्रीमन्नृसिंह भगवत्करुणाकटाक्षैः शरणम् भवतः शरणे जगताम् भववेकरसागरविस्तरणौ करुणावरुणालय हेन्द्रहरे विजयी भवभोः शरणम् भवतः शरणे जगताम् भववेकरसागरविस्तरणौ करुणावरुणालय हेन्द्रहरे विजयी भवभोः